శ్రీ గురుభ్యో నమః. శ్రీమాత్రే నమః. వెల్కమ్ టు వేదజనని. దేవి మాహాత్మ్యం కీలక స్తోత్రం. ఓం నమః చండికాయై. మార్కండేయ ఉవాచ. ఓం विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे. सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकम् सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः. सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति. न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम्. समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः. कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्. स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारसः. समाप्तिर्न च पुण्यस्य तां यतावन्नियन्त्रणाम्. सोऽपि क्षेममवाप्नोति सर्वमेवन्न संशयः. कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यतैषा प्रसीदति. इत्थं रूपेण कीलेन महादेवेन कीलितम्. यो निष्कीलां विधायैनान् नित्यं जपति संस्फुटम्. स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः. न चैवाप्यटतस्तस्य भयं क्वापीह जायते. नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात्. ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति. ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः. सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्. शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः. भवत्येव समग्रापि ततः प्रारभ्यमेव तत्. ऐश्वर्यै यत्प्रसादेन सौभाग्यारोग्यसम्पदः. शत्रुहानिः परो मोक्षस्तूयते सा न किञ्जनैः. इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः. स रहस्यर्चनोपेतः समस्तः फलमश्नुते. इति कीलकस्तोत्रं संपूर्णम्. I request you to subscribe to Vedajanani and hit a like and share with your family and friends.